सचिदानन्द सद्गुरु साईनाथ महाराज की जय हे उनिया पञ्चारती करु बाबा से आरती करु साई से आरती करु बाबा से आरती उतार उतार उता। भगवान् धुना सकलान्ते सङ्घटनिरसारे शिलपरिदे तद्दश कृष्णानि गावे

हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्री गुरुदेवादत्त हरि ओम् यज्ञेन यज्ञमय यन्द भेमासानि हरमाणि प्रथमान्यासान्न महिमानः स्वचन्द्रयत्र पूरवे साध्याः सन्ति देवाः ॐ राजाधिराजाय राजाय प्रमेय नमो वयं वै श्रवणाय कुर्महे समे कामानकामकामाय मह्याम् मेश्वरो वै श्रवणो तथा भुवे वै श्रवणाय महा ेष राज्यम्भोजं स्वारा जम् वैराजम् भारमे जम् राजम् महारा जमाधिपत्यमयम् समन्त पर्या एषा सार्वभौमः सार्वन्तारा परा रदातौ पृथ्ये समुद्र परयन्ताया एकरायदेष श्लोकाभिधीतो मरुतः परवे मरुतस्या परवेक्षारो आदिश्य तस्य कामप्रेर् विषवे देवा श्रीनारायण वासुदेवाय सचिदानन्द साईनाथ महाराज तुला ते कसे रे स्तमावे अनंता तुला कसे रे नमावे अनंता मुखा शिशे शकादा नमस्कार साष्ट्री साई नाता स्वभावे प्रभावे ेतरि भटि साठे स्वभावे करावे जगाता मा नमस्कार माय श्री साईनाथा साष्टाङ्गीसायि सदाता वृेरो सदाता भयासन्तलीरा विधेराज्ञलोकान् परितो जनाला परीरान्तरि ज्ञान कैवल्यदाता नमस्कार साष्टांग श्री साई नाथ परा लाजमान ला वाचा परा साधने भूत साचा साई प्रे माया नमस्कार साष्टांग श्री साई नातावे गाल प्रेमे निरा ग्रास आता। नमस्कार साष्टाङ्गी साई माता सुहाधिक जाञ्जा परा वन्दितादि शुभाधिकजा समाध त्वदेवी प्रयागा गोपमाले सदा रङ्गले स्वरूपे मिळाले परे रास क्रीडा समे कृष्णनाथा नमस्कार साष्टाङ्गी सायि नाखा पुरामा माँग गतो मा गणे एकदा वे राजो ऋतो दीर्त्यन्त भावे भवि मोहने राजहातारि याता नमस्कार श्री सायारा ऐ सायै माताय दृगम्बरा अक्षयपमतारा सरमहिला पततु शकुतारा अनो संवारहेतम् स्वभक्वे छयामानुषं दर्शयन्तम् नमामेश्वरम् सद्गुरुं सायिनाथम् स्वभद्वान्तं स्वमाताण्डमिद्रम् मनोवागते जगद्व्यानकं निर्मलं मेरुनताम् नमामेश्वरम्

सद्गुरुं सायिनाथम् अमेकाश्रुतातर्जलेनाविलासय स्वभावेश्रुतेशा न भास्वप्रभावम् अहं मा वहीनं प्रसन्नात्मभावम्मेश्वरं सद्गुरुं सायिनाथं स्वधामेश्वरमाराममेवाभिरामं स्वनासाय गणै संस्तुतम् the am कृता निखिल नृणाम् सर्वार्थसिद्धि प्रदा युषमत्पादरज प्रभावमतुलम् दातापि वक्ता क्षमः सज भक्त्या शरणम् कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो परेश मम साईरूपधर राघवोत्तम भक्त कामविबुद्रुमम् प्रभु माययोपहत चित्तशुद्धये चिन्तयाम्यह महरणशम् मुदा सुरत् सुधांसो प्रतिमम् प्रकाश कृपात पत्रम् तव सायिनाथ त्वदेय समाश्रितानाम् स्वच्छाय उपासनादेवतसायिनाथ समे रमयोपासनिनास्तु तस्त्वम् रमेन्मणोन्मे तव पादयुगमे भृङ्गयथाब्जे मकरन्दलुब्धः अनेकजल मारजित भवेद्भवद पाद मस्व सर्वान् पराधपुञ्जकान् प्रसेद साये दयानिधे श्री सायिनाथ चित्ता चित्तास्तपाद सेवनरता सर्व पञ्च भक्त्या संसारजन्यतो निर्गता श्रे कैवल्यधाम परमम् समवाप्नुवन्ति श्रोत्रमेतत्पठे भक्त्या यो नरः सन्मनः सदा सद्गुरो सायिनाथस्य कृपापात्रम् भवे ध्रुवम् करचरण कृतं वा काजम् कर्म वा श्रवणेन जं वा मानसंवापराध वा सर्वमे तक्ष्व जय जय करुणार्थे श्री प्रभो सायनाथ श्री सचिरानन्दो साईनाथ महाराज की जय नन्द सगुरु